नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। पश्चिम बंगाल, आसाम, तमिलनाडु, केरला, पुदुचेरी विधानसभा निर्वाचनानां मतगणना अद्य प्रातः 8:00 आरप्स्यते। निर्वाचन आयोगेन एतदर्थं सर्वाः सज्जताः कृताः। आसामस्य 26,100तमम् आसनेषु केरलस्य 40,100, पुदुचेरी केन्द्रशासितप्रदेशस्य 30 आसनेषु च एप्रिल मासस्य 9 दिनाङ्के मतदानम् अभवत्। एवमेव तमिलनाडोः 34,200 आसनेषु सहैव पश्चिम बंगाले च प्रथमचरणाय 52,100 आसनेषु च एप्रिल मासस्य 23 दिनाङ्के मतदानम् अजायत। पश्चिम बंगाले मतगणना सुरक्षायाः दृढप्रबन्धेषु 77 मतगणना केन्द्रेषु सम्पत्स्यते। आयोगेन मतगणना केन्द्राणां परितः शान्ति व्यवस्थायाः सुचारु सञ्चालनाय व्यापक प्रबन्धाः कृताः। अपरत्र असम राज्य विधानसभायाः 26,100 आसनानां कृते 35 उपजनपदानां 40 केन्द्रेषु दृढ सुरक्षा व्यवस्थायां मतगणना भविष्यति। राज्ये एप्रिल मासस्य 9 दिनाङ्के प्रायः 87% मतदानम् अभवत्। पुदुचेरी विधानसभा निर्वाचनस्य मतगणनायै सुरक्षायाः पर्यवेक्षणस्य च सुदृढाः प्रबन्धाः कृताः। पुदुचेरी क्षेत्रस्य सर्वेषां 30 विधानसभा आसनानां मतगणना कराईकल यानं माहे नगरेषु सम्पत्स्यते। पश्चिम बंगालस्य दक्षिण 24 परगना जनपदस्य फ्लाटा विधानसभा क्षेत्रस्य सर्वेषु 85,200 मतदानकेन्द्रेषु मे मासस्य 21 दिनाङ्के पुनर्मतदानं भविष्यति। मतगणना मे मासस्य 24 दिनाङ्के सम्पत्स्यते। निर्वाचन आयोगेन विज्ञापितं यत् एप्रिल मासस्य 29 दिनाङ्के सम्पन्नायां मतदान प्रक्रियायां लोकतान्त्रिक प्रक्रियायाः व्यापक उल्लङ्घनम् आलक्ष्य एषः निर्णयः स्वीकृतः। पर्यवेक्षकैः तावत् इलेक्ट्रॉनिक वोटिंग यन्त्रैः सह संकेतभङ्गः, मतदातृभ्यः भयप्रदर्शनं तथा मतदान नियमानाम् उल्लङ्घनम् इत्यादीनां गम्भीर त्रुटीनां सूचना प्रदत्ता। बहुषु केन्द्रेषु ईवीएम यन्त्राणां पिञ्जोपरि कृष्णपट्टिकाः योजिताः आसन्। अनधिकृत व्यक्तीनां मतदानकेन्द्रेषु प्रवेशः तथा अन्यजनैः मतदानकरणम् इत्यादीनां घटनानाम् अपि पुष्टिः कृता। दिल्ल्याः विवेक विहार क्षेत्रे ह्यः प्रातः चतुर्थात्मके भवने भीषण अग्निकाण्डे 9 जनाः मृत्युमपगताः। घटनायाः सूचनां प्राप्यैव 14 दमकल वाहनानि घटनास्थलं प्रति प्रेषितानि। अग्निशामक अधिकारिणः मुकेश वर्मणः वक्तव्यानुसारं प्रातः 25 निमेषाधिक 6:15 अग्नौ पूर्णतया नियन्त्रणं जातम्। दिल्ल्याः उपराज्यपालः तरनजीत सिंह संधुः एवं मुख्यमंत्री रेखा गुप्ता इत्येतौ घटनामालक्ष्य गंभीरं शोकं प्रकटितवन्तौ। पश्चिमेष्या क्षेत्रे जायमानस्य संघर्षस्य मध्ये ओपेक प्लस देशैः जून मासे तैलोत्पादनस्य लक्ष्यं वर्धयितुं सैद्धान्तिकरूपेण सहमतिः प्रकटिता। प्रतिवेदनानुसारं 7 ओपेक प्लस देशाः आगामी मासे तैलोत्पादनस्य लक्ष्यं प्रतिदिनं प्रायः 88,000 1,00,000 बैरल परिमाणेन वर्धयितुं सहमताः सन्ति। प्रधानमंत्री नरेंद्र मोदी अवदत् यत् गैलेक्स आई इत्यस्य मिशन दृष्टिः भारतस्य अंतरिक्षायां महतोपलब्धिः अस्ति। विश्वस्य प्रथमस्य ऑप्टो सार इत्यस्य उपग्रहस्य भारतस्य
बृहत्तमस्य निजी निर्मितस्य उपग्रहस्य च सफलप्रक्षेपणं नवकल्पनाय राष्ट्रनिर्माणाय च यूनाम् उत्साहस्य प्रमाणम् अस्ति इति श्रीमोदिना सामाजिकान्तर्जालीयपटले उक्तम्। तेन गैलेक्स आई इत्यस्य संस्थापकेभ्यः सम्पूर्णदलाय च अभिनन्दितम्। केन्द्रीय संसदीय कार्यमन्त्री तथा वरिष्ठ भाजपा नेता किरेन रिजिजू इत्यनेन आरोपितं यत् सर्वाणि विपक्षिदलानि निरन्तरं शासकीय संस्थासु निर्वाचन आयोगे ईवीएम यन्त्रेषु प्रसारमाध्यमेषु च आक्षेपं कृत्वा सम्प्रति न्यायपालिकायां दोषारोपणं कुर्वन्ति। भारत ऋतुविभागेन पूर्वोत्तर भारते केरलं राज्ये माहे प्रदेशे पश्चिमबंगे सिक्किमे तमिलनाडु प्रदेशे पुदुचेरी प्रदेशे पृथक पृथक स्थानेषु प्रचंड वृष्टेः पूर्वानुमानं प्रकटितम् अस्ति। जम्मू कश्मीरे लदाखे छत्तीसगढ़े तटीय आंध्र प्रदेशे च मेघवृष्टेः विद्युत्स्खलनस्य च संभावना विद्यते। हरियाणां चंडीगढ़े दिल्ल्यां बिहारे ओडिशायां केरलं प्रदेशे पंजाबे मध्यप्रदेशे चापि तथैव स्थितेः संभावना वर्तते। विभागेन तटीय आन्ध्रप्रदेशस्य केषुचित् स्थानेषु उष्णतरङ्गस्य स्थितेः अनुमानं प्रकटितम्। ऋतुविभागस्य अनुसारं तमिलनाडु पुदुचेरी कराईकल प्रदेशस्य अद्य उष्ण आर्द्र ऋतोः स्थितिः भवितुम् अर्हति इति वार्ताः। धन्यवादाः।